Hari Om Namaste. Let us chant Srimad Bhagavad Gita, third chapter, Karma Yoga, shlokas 21 and 22. Yadyada charati shreshthah tatta devetaro janah sayat pramanam kurute lokastadanu vartate name parthasti kartavyam trishu lokeshu kinchana नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि. यद्यदाचरति श्रेष्ठः यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते लोकस्तदनुवर्तते. न मे पार्थास्ति कर्तव्यं न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि वर्त एव च कर्मणि. हरिः ओम्.